अथ ऋणमोचक मंगलस्तोत्रम्। ॐ अस्य भौम स्तोत्रस्य गर्गः ऋषिः मंगलो देवता नुष्टुप्छन्दः ऋणापहरणे पाठे विनियोगः। ॐ मंगलो भूमिपुत्रश्च ऋणकर्ता धनप्रदः स्थिरामनो महाकायः सर्वकर्म विरोधकः लोहितो लोहितायश्च सामगानां कृपाकरम् धर्मात्मजः कुजो भूमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टिकर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं च जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रं मङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अंगारको महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मरणमाशु विनाशयः। ऋणरोगादिदारिद्र्यं ये चान्येऽपमृत्यव भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्रदुराराध्य भोगमुक्तिजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात्। विरञ्चि शक्रादिविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रुणा च भयाततः। एभिर्द्वादशभिषु लोकैर्यः स्तौति च धरासुतं महती श्रियमाप्नोति ह्यपरो धनदो युवः। इति श्रीस्कन्दपुराणे भार्गव प्रोक्तः ऋणमोचन मंगल स्तोत्रम संपूर्णम्।